हरिः ओम् नमः सर्वेभ्यः। भाषापाकः द्वितीयः इत्यस्य अद्य 18 पाठः। हीनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। पूर्वस्मिन् वर्गे णिजन्तप्रकरणस्य अध्ययनं समाप्तम्। अद्य अग्रे सरामः। अग्रिमः विषयः कारकप्रकरणम् इति। अस्मिन् प्रकरणे आहत्य 8 लेखाः सन्ति। अद्य चतुर्णां लेखानाम् अग्रिमदिने चतुर्णां लेखानां च अध्ययनं करिष्यामः। कारकप्रकरणस्य विषये आदौ केचन विषयाः पीठिकारूपेण द्रष्टव्याः। तत्र मुख्यरूपेण किं कारकम् इति चेत् क्रियाजनकं कारकम् इति तस्य मुख्या व्याख्या अस्ति। क्रियाजनकं जनकम् इत्युक्ते तस्य सिद्धौ क्रियायाः सिद्धौ यत्किमपि उपयोगि वर्तते, यत्किमपि आवश्यकं वर्तते, तस्य सर्वस्यपि कारकम् इत्यनेन निर्देशः क्रियते। क्रियायाः सिद्ध्यर्थं यत्किमपि आवश्यकं तस्य कारकसंज्ञा भवति। क्रियान्वयी कारकम् इति अपि कश्चन पक्षः अस्ति, परन्तु मुख्यरूपेण तु क्रियाजनकं कारकम् इत्येव उच्यते। तत्र कर्तृकारकं, कर्मकारकं, करणकारकं, सम्प्रदानकारकं, अपादानकारकं, अधिकरणकारकम् इति 6 कारकानि प्रामुख्येन सन्ति। प्रत्येकं कारकस्य क्रियायाः सिद्ध्यर्थं किञ्चित् प्रयोजनम् अवश्यं वर्तते। यथा क्रियां करोति सः कर्ता, क्रियया कर्ता यस्य इच्छां करोति, यद् आप्तुमिच्छति तत् कर्म, क्रियायाः साधनं तत् करणं, दानक्रियायाः विषये तस्याः क्रियायाः येन सह सम्बन्धः तत् सम्प्रदानं, यस्मात् कश्चन वियोगः भवति तदपादानम्, अन्ते च क्रिया यत्र भवति तदधिकरणम् इति सामान्यरूपेण एतेषां सर्वेषां कारकाणाम् अर्थः व्याख्या वा वक्तुं शक्यते। तत्र प्रत्येकं कारकस्य क्रियया सह सम्बन्धः अस्ति। अतः अग्निः नास्ति चेत् पचनक्रिया न भवति, रामः नास्ति चेत् दानक्रिया न भवति, वृक्षः नास्ति चेत् पतनक्रिया न सम्भवति, महानसः किचन् पाकगृहं नास्ति चेत् पचनक्रिया न सम्भवति, देवदत्तः नास्ति ओदनः वा नास्ति चेदपि पचनक्रिया न सम्भवति। अनेन प्रकारेण सर्वेषाम् अपि एतेषां क्रियाजनकत्वम् अस्ति। अतः एतेषां सर्वेषां कारकम् इति संज्ञा दीयते। कारकाणां विषये इतोपि बहवः विषयाः वक्तव्याः अवश्यं विद्यन्ते, परन्तु अस्माकम् अध्ययनम् अत्र भाषापाकपुस्तके विद्यमानानां लेखानां विषये अस्ति। अतः पीठिकारूपेण इत्यनेनैव अलम् इदानीम् अत्र लेखानाम् अध्ययनं प्रारभामहे। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 88-शततमः 89-शततमः पाठः, एतयोः मिलित्वा अत्र अध्ययनं कुर्मः। तत्र एतयोः पाठयोः अकर्मकधातूनां विषये अपि कुत्रचित् कर्मत्वं कथं सम्भवति तस्मिन् विषये विस्तरेण प्रतिपादितम् अस्ति। The topic is very interesting and the topic is extremely complex. Please pay full attention. तत्र वाक्यपदीये भर्तृहरिणा विरचिते वाक्यपदीये पदकाण्डे साधनसमुद्देशे कश्चन श्लोकः वर्तते, तेन प्रारम्भं कुर्मः। तत्र भर्तृहरिणा किमुच्यते? कालभावार्थदेशानामन्तर्भूतक्रियान्तरैः सर्वैः अकर्मकैः योगे कर्मत्वम् उपजायते। यद्यपि अस्याः कारिकायाः अर्थः इदानीं न स्पष्टः, तथापि अत्र व्याख्यानं किमस्ति? अकर्मकाणां कथं कर्मणा योगः, अकर्मकधातवः ये सन्ति तेषां विषये अपि कुत्रचित्
कर्मत्वं कर्मपदम् अवश्यं भवितुम् अर्हति तस्मिन् विषये अत्र किञ्चित् चिन्तनं कृतमस्ति। अस्मिन्नेव सन्दर्भे एका प्राचीना उक्तिः वार्तिकम् अपि वर्तते। अकर्मकधातुभिः योगे देशः कालः भावः गन्तव्यः अध्वा गमनस्य परिमाणं like miles, kilometers, क्रोशः and so on. So गन्तव्यः अध्वा एतेषां सर्वेषां कर्मसंज्ञा भवति। अकर्मकधातुभिर्योगे देशः कालो भावो गन्तव्योऽध्वा च कर्मसंज्ञकः इति वाच्यम्। इत्यस्मिन्नेव सन्दर्भे तत्र एकं श्लोकवार्तिकमपि दीयते। कालभावाद्वगन्तव्याः कर्मसंज्ञा ह्यकर्मणां देशश्च कर्मकाणां च कर्मसंज्ञा भवेदिह। अत्र भर्तृहरिणा यत्किमपि उक्तं नो चेत् अत्र वार्तिकं यत्किमपि अस्ति एतेषां सर्वेषां कः अर्थः इति चेत् कालः भावः मार्गस्य परिमाणं द मेजर ऑफ अ डिस्टेंस तथा च स्थलं देशः एतेषां वाचकाः शब्दाः अकर्मकधातूनां योगे अपि कर्मत्वं स्वीकुर्वन्ति। तदर्थं पूर्वस्मिन् पृष्ठे दर्शितं कालभावाद्धुगन्तव्या कर्मसंज्ञा ह्यकर्मणाम् इति वार्तिकं नियमरूपेण स्वीक्रियते इति वार्तिकं तत्र आधाररूपेण स्वीक्रियते। अतः कालः भावः मार्गस्य परिमाणं तथा च देशः एतेषां वाचकाः शब्दाः अकर्मकधातूनां योगे अपि कालभावाद्वगन्तव्याः कर्मसंज्ञा ह्यकर्मणाम् इति वार्तिकेन कर्मत्वं स्वीकुर्वन्ति। कानिचन उदाहरणानि पश्यामः स्पष्टं भवेत्। देवदत्तः मासम् आस्ते इति प्रयोगः। आस्ते आस इति अदादिगणस्य धातुः तिष्ठति स्टेज रिमेन्स उपविशति इति अर्थः। देवदत्तः मासम् आस्ते इत्यस्य कः अर्थः? एकमासस्य अवधिं यावत् सः तिष्ठति। देवदत्तः कस्मिंश्चित् तीर्थक्षेत्रे कुत्रचित् वा मासम् आस्ते एकमासं यावत् तिष्ठति। अत्र वस्तुतः धातुपाठे आस इति अकर्मकः धातुः अस्ति। इवन when we say उपविशति तत्र कर्मणः किमपि प्रयोजनं न। उपविशति इत्यत्र अकर्मकत्वमेव। परन्तु अत्र अस्मिन् वाक्ये मास इति शब्दस्य कर्मसंज्ञा क्रियते। अतश्च अत्र कर्मणि द्वितीया इति द्वितीयायाः प्रयोगः कृतः दृश्यते। देवदत्तः मासम् आस्ते इति प्रयोगः। For many of you this will be a new style of writing statements. देवदत्तः मासम् आस्ते इत्यत्र आस इति अकर्मकः धातुः, परन्तु तद्योगे कालवाचकः मास इति शब्दः कर्मत्वं प्राप्नोति। अन्येषाम् अपि शब्दानाम् उदाहरणानि पश्यामः। भावः इत्युक्ते सम एक्शन क्रिया। देवदत्तः गोदोहम् आस्ते। While the cow is being milked, during that time Devadatta stays over there. यावत् गवां दोहनं प्रचलति तावत् सः तत्र तिष्ठति। पुनरेकवारम् अत्र भावः निर्दिष्टः अस्ति। दोहनम् इति तत्र भावः, तस्य अपि विषये अत्र कर्मत्वं गोदोहम् इत्यस्य शब्दस्य अत्र कर्मत्वं भवति। मार्गस्य परिमाणं क्रोशम् इति उदाहरणं। देवदत्तः क्रोशम् आस्ते। एकः क्रोशः इति अन्तरं यावत् याने शकटे वा सः तिष्ठति इति आशयः। देवदत्तः क्रोशम् आस्ते, अत्र क्रोशम् इत्यस्य कर्मत्वम्। देवदत्तः कुरून् आस्ते। कुरु इत्युक्ते कश्चन प्रदेशः, कश्चन देशः। देशस्य यानि अभिधानानि, देशस्य यानि नामानि, तेषां नित्यं बहुवचने एव प्रयोगः भवति। अतः देवदत्तः कुरून् आस्ते इत्युक्ते कुरूणां देशे तिष्ठति इति अर्थः। एतेषु सर्वेषु अपि उदाहरणेषु
आस इति अकर्मकधातुः अस्माभिः उदाहरणरूपेण स्वीकृतः। तत्र मासं, गोदोहं, क्रोशं, कुरून् इति सर्वाणि कर्मपदानि सन्ति। अत्र अकर्मकधातोः योगे अपि कथं कर्मपदं तत्र अन्वयं प्राप्नोति इति चेत् वस्तुतः एतेषु सर्वेषु अपि उदाहरणेषु आस उपवेशने इति धातोः व्याप्तिः spanning over a certain period or certain action or certain place or certain distance, so some kind of vyaptihi span ityasmin sandarbhe vyavaharah kriyate. You are actually combining two actions together. आस्ते इति तत्र एकः धातुः, परन्तु अनेन धातुना अत्र अर्थद्वयस्य युगपत् निर्देशः भवति। उपवेशनक्रिया इति प्रथमः अर्थः, परन्तु व्याप्तिः इति अपरा क्रिया। मासम् आस्ते इत्यत्र केवलम् आस्ते इति नास्ति, अपि तु आसनक्रियायाः व्याप्तिः एकमासं यावत् अस्ति इति अत्र आशयः। आसनेन नो चेत् आसनक्रियया मासं व्याप्नोति। इदानीम् अत्र क्रियाद्वयमस्ति। तत्र यद्यपि आस्ते आसनक्रिया अकर्मका, यद्यपि आसनक्रियायाः अकर्मकत्वं, तथापि व्याप्नोति इत्यस्याः क्रियायाः सकर्मकत्वमेव। अतः अत्र व्याप्नोति इत्यस्य कर्मपदरूपेण तत्र मासम् इति शब्दः कर्मत्वं प्राप्तुम् अर्हति। यद्यपि वाक्ये व्याप्नोति इति क्रियापदस्य प्रत्यक्षः प्रयोगः न क्रियते, तथापि सर्वेषु अपि एतेषु उदाहरणेषु देवदत्तः मासम् आस्ते इत्यत्र देवदत्तस्य आसनक्रियायाः व्याप्तिः एकमासं यावदस्ति। देवदत्तः गोदोहम् आस्ते, आसनेन गोदोहनक्रिया व्याप्यते, आसनेन क्रोशः व्याप्यते, आसनेन कुरुदेशः व्याप्यते इति अत्र सर्वः आशयः। अनेन प्रकारेण यद्यपि केवलम् एकः एव आस इति अकर्मकः धातुः, तथापि व्याप्नोति इति अर्थस्य तत्र गर्भे उपस्थितिः अस्ति। अतः अत्र अवश्यम् अकर्मकधातोः योगे अपि मासं, गोदोहं, क्रोशम् इत्यस्य सर्वस्य कर्मत्वं भवितुम् अर्हति। परन्तु यत्र व्याप्तेः विवक्षा नास्ति, केवलम् आस्ते इत्येव अस्माभिः वक्तव्यं, तत्र तु कालः, भावः, मार्गपरिमाणम् एतेषां वाचकाः शब्दाः अकर्मकधातूनां योगे कर्मत्वं नैव स्वीकुर्वन्ति। अतः तत्र कर्मत्वस्य उपस्थितिः, कर्मकारकस्य उपस्थितिः इति आस इति अकर्मकधातोः वैशिष्ट्यं नास्ति, अपि तु तेन अकर्मकधातुना सह अन्यः व्याप्त्यर्थः तत्र वर्तते वा इति चिन्तयित्वा तत्र कर्मपदं भवति उत न भवति इत्यस्य निर्णयः करणीयः। यथा देवदत्तः कटे आस्ते, तत्र कट इति स्थलमेव अस्ति, परन्तु तत्र व्याप्तेः विवक्षा नास्ति। Vivaksha means your intention of speaking. Only the speaker will have a certain vivaksha. Vivaksha cannot be defined by grammar. So you have to decide what you want to express. यदि भवतां विवक्षा केवलं तत्र आधारः इति अस्ति, तर्हि तत्र अधिकरणस्यैव प्रयोगः, अतः सप्तम्याः प्रयोगः भवति। परन्तु यत्र आधारेण सह व्याप्तेः अपि विवक्षा अस्ति, तर्हि तत्र देवदत्तः मासम् आस्ते अनेन प्रकारेण, देवदत्तः कुरून् आस्ते अनेन प्रकारेण प्रयोगः सम्भवति। अतः अस्मिन्नेव सन्दर्भे कैयटः किं वदति? कटे आस्ते इत्यत्र आसनमात्रे अनङ्गीकृतक्रियान्तरे, यदि तत्र अन्या क्रिया भवेत्
तर्हि तत्र कर्मत्वं भवेत्। केवलम् आसनम् अस्ति तर्हि तत्र कर्मत्वं न भवति इति आशयः। अनेनैव प्रकारेण देवदत्तः मासे आस्ते। पूर्वमस्माभिः किं दृष्टं? देवदत्तः मासम् आस्ते। इदानीं किम् अस्माभिः दृश्यते? देवदत्तः मासे आस्ते। मासे आस्ते इत्यत्र अपि केवलम् आधारस्य विवक्षा अस्ति, व्याप्तेः विवक्षा नास्ति। अतः अत्र सामान्यरूपेण अधिकरणस्यैव प्रयोगः भवति। एतादृशाः प्रयोगाः सर्वत्र दृश्यन्ते। यत्र व्याप्तेः विवक्षा अस्ति तत्र कर्मत्वेन प्रयोगः, यत्र व्याप्तेः विवक्षा नास्ति तत्र अधिकरणरूपेण नो चेत् अन्यत् कारकमस्ति तस्य आधारेण प्रयोगः। यथा भाष्ये अपि समां समां विजायते इत्यस्मिन् सूत्रे भाष्ये भाष्यकारः वदति समायां समायां विजायते। विजायते इति अकर्मकः धातुः। समा इत्युक्ते वर्षं, वर्षे प्रत्येकस्मिन् वर्षे गर्भं धारयति इति अर्थः। अत्र केवलम् आधारस्य विवक्षा अस्ति, तत्र व्याप्तेः विवक्षा नास्ति। अतः अत्र भाष्यकारेण अपि समायां समायां विजायते अत्र सप्तमी विभक्तेः प्रयोगः कृतः अस्ति, परन्तु सूत्रे पश्यामश्चेत् समां समां विजायते तत्र अवश्यं द्वितीयया सह प्रयोगः कृतः दृश्यते। अनेन प्रकारेण यादृशी विवक्षा वर्तते तादृशम् अकर्मकधातूनां योगे कर्मपदं नो चेत् कर्मपदं विना अपि प्रयोगः सम्भवति। तत्र किं ज्ञेयं? व्याप्तिः इति विवक्षा अस्ति चेत् विशिष्टानां शब्दानाम् इत्युक्ते कालवाचकाः शब्दाः, भाववाचकाः शब्दाः, स्थलवाचकाः शब्दाः, मार्गस्य परिमाणवाचकाः शब्दाः, एतेषां योगे एव अकर्मकधातूनां विषये अपि कर्मपदस्य उपस्थितिः भवितुम् अर्हति। किञ्चित् अग्रे गच्छामः। इदानीं तत्र अष्टाध्याय्यां द्वितीयाध्यायस्य तृतीये पादे एकं सिमिलर् लुकिंग तादृशमेव किन्तु भिन्नः यस्य अर्थः अस्ति तादृशं सूत्रं विद्यते। किमिदं सूत्रं? कालाध्वनोरत्यन्तसंयोगे काल तथा च अध्वा मार्गस्य परिमाणम् इत्येतयोः विषये इत्येतयोः सन्दर्भे यत्र अत्यन्तसंयोगः, क्लोज प्रॉक्सिमिटी, क्लोज रिलेशनशिप, टाइट कपलिंग, अत्यन्तसंयोगः वर्तते तत्र कालवाचकस्य अध्ववाचकस्य वा शब्दस्य द्वितीया विभक्तिः भवति। किमुच्यते? कालेन सह अध्वना सह वा अत्यन्तसंयोगः वर्तते चेत् कालवाचकस्य अध्ववाचकस्य वा शब्दस्य द्वितीया विभक्तिः भवति। अंडरस्टैंड दिस वेरी केयरफुली। पूर्वं किं दृष्टं? कर्मपदं भवति, कर्मसंज्ञा भवति। इदानीं तादृशं नोच्यते, इदानीं द्वितीया विभक्तिः भवति इति उच्यते। उदाहरणानि कानि? देवदत्तः मासम् अधीते। अध्ययनक्रिया, तस्याः कर्ता देवदत्तः। इयम् अध्ययनक्रिया एकमासं यावत् अखण्डरूपेण प्रचलति। मासात् अनन्तरम् अध्ययनक्रिया नास्ति, मासात् पूर्वम् अध्ययनक्रिया नास्ति। So there is a close coupling of the अध्ययनं with 1 month. तत्र एकमासेन सह अध्ययनस्य अत्यन्तसंयोगः। अतः एतेषु स्थलेषु मासम् इत्यस्य द्वितीया विभक्तिः भवति। देवदत्तः मासम् अधीते इति कालस्य उदाहरणम्। देवदत्तः क्रोशम् अधीते इति मार्गस्य उदाहरणम्। अध्ययनक्रिया एकक्रोशं मार्गं यावत् प्रचलति. So maybe he was constantly memorizing his sutras, his studies. So एकं क्रोशं यावत्, तस्मात् पूर्वम् अपि न तस्मात् अनन्तरम् अपि न। अतः तादृशस्य अध्ययनस्य क्रोशेन सह अत्यन्तसंयोगः अस्ति। अतः तत्र क्रोशम् इति द्वितीया विभक्तिः प्रयुक्ता दृश्यते।
अनेनैव प्रकारेण देवदत्तः मासम् आस्ते इति वाक्यस्य भिन्नप्रकारेण साधुत्वं भवितुम् अर्हति आसनक्रियायाः कालेन सह अत्यन्तसंयोगम् अत्र स्वीकृत्य he used to stay in that house for 1 month continuously, not after that, not before that, परन्तु तादृशम् एकमासं यावत् तत्र आसनक्रियायाः अत्यन्तसंयोगः आसीत्, कालेन सह क्रियायाः अत्यन्तसंयोगः आसीत्। अत्र एतादृशं संयोगं दृष्ट्वा देवदत्तः मासम् आस्ते इत्यत्र अनेन सूत्रेण अपि द्वितीया विभक्तिः साधुत्वं प्राप्नोति। अत्र किं स्मर्तव्यं? पूर्वमपि मया उक्तम्, इदानीं पुनरेकवारं वदामि। अत्र मासं नो चेत् क्रोशम् इत्यस्य कर्मत्वं नास्ति. This is an akarmaka dhatu. It does not have a vivaksha of vyapti. व्याप्तिः इत्यस्याः विवक्षायाम् अवश्यं कर्मत्वं विद्यते, परन्तु इदानीं व्याप्तिः इति नास्ति. He might not be studying 24/7, so the entire time is not being used in the studies, परन्तु अत्यन्तसंयोगः अस्ति. अतः यत्र देवदत्तः एकमासं यावत् आस्ते इत्युक्ते मध्ये मध्ये गृहात् बहिः अपि गच्छति, परन्तु सामान्यरूपेण तस्मिन् काले तत्र तस्मिन् गृहे निवसति इति अर्थः. तत्र अत्यन्तसंयोगस्य ग्रहणं कृत्वा अत्यन्तसंयोगस्य विवक्षायाम् अत्र कालाध्वनोरत्यन्तसंयोगे इत्यनेन केवलं द्वितीया विभक्तिः भवति, अत्र कर्मत्वं नास्ति. अतः इयम् उपपदद्वितीया विभक्तिः अस्ति इति स्मर्तव्यम्. कः अर्थः? देवदत्तः मासम् आस्ते इति वाक्यं स्वीकुर्मश्चेत् अस्मिन् वाक्ये द्वेधा अर्थसङ्गतिः. You can interpret this sentence in two different ways. कालवाचकस्य शब्दस्य यथा मासम् अकर्मकधातोः योगे यथा आस इति धातोः योगे व्याप्तेः विवक्षायां व्याप्तिः यदि अस्माकं मनसि अस्ति तर्हि कालभावाद्गन्तव्या कर्मसंज्ञा ह्यकर्मणाम् इति वार्तिकेन कर्मसंज्ञा भवति, ततः कर्मणि द्वितीया इति कारकद्वितीया विधीयते. So that is one way of interpreting this particular statement. I will come to this remaining part, परन्तु अग्रे गच्छामः. द्वितीया पद्धतिः का? व्याप्तेः विवक्षा नास्ति, परन्तु अत्यन्तसंयोगः अस्ति, तर्हि कालाध्वनोरत्यन्तसंयोगे इति सूत्रेण अत्र उपपदद्वितीया विभक्तिः भवति. अतः देवदत्तः मासम् आस्ते इत्यत्र व्याप्तेः विवक्षायां कर्मत्वात् द्वितीया, नो चेत् अत्यन्तसंयोगस्य विवक्षायाम् उपपदद्वितीया इति उभयथा अर्थः सम्भवति. इदानीम् एतयोः द्वयोः अर्थयोः कः भेदः इति चेत् यत्र कर्मसंज्ञकं पदं तदनुषङ्गेन द्वितीया विभक्तिः विद्यते, तत्र अस्य वाक्यस्य कर्मणि प्रयोगे कर्मपदस्य प्रथमा विभक्तिः भवति. अतः देवदत्तः मासम् आस्ते इत्यत्र व्याप्तेः विवक्षायां यत्र कर्मसंज्ञां कृत्वा कर्मणि द्वितीया इति कारकद्वितीया विधीयते, तत्र अस्य वाक्यस्य कर्मणि प्रयोगे कर्मपदस्य प्रथमा विभक्तिः भवति. अतः देवदत्तेन मासः आस्यते इति प्रयोगः साधुत्वं प्राप्नोति. देवदत्तः इति कर्ता, तस्य तृतीया विभक्तिः, मासम् इति कर्म तस्य प्रथमा विभक्तिः, क्रियापदस्य कर्मणि प्रयोगः देवदत्तेन मासः आस्यते इति प्रयोगः. परन्तु यत्र अत्यन्तसंयोगरूपेण केवलम् उपपदद्वितीया विभक्तिः अस्ति, तत्र कर्मत्वं नास्ति. अतः तत्र भावे प्रयोगे कर्मपदं नास्ति, अतः भावे प्रयोगः एव सम्भवति. भावे प्रयोगे तत्र मासम् इत्यस्य परिवर्तनं न
न भवति तत्र तस्य प्रथमा विभक्तिः न विधीयते। अतः देवदत्तेन मासं मास्यते इति प्रयोगः साधुत्वं प्राप्नोति। This is extremely important. Please make sure you understand this. यत्र कर्मसंज्ञा अस्ति, यत्र व्याप्तेः विवक्षा अस्ति, तत्र कर्मणि प्रयोगे मासम् इत्यस्य मासः इति परिवर्तनम्। अतः देवदत्तेन मासः आस्यते इति प्रयोगः। यत्र कर्मसंज्ञा नास्ति, यत्र केवलम् उपपदद्वितीया विभक्तिः विधीयते, तत्र भावे प्रयोगे मासम् इत्यस्मिन् परिवर्तनं न भवति। देवदत्तेन मासं मास्यते इति प्रयोगः तत्र संगच्छते। किंच यत्र कर्मसंज्ञा भवति तत्रापि धातुः मूलरूपेण अकर्मकः अस्ति। Just because you get a karma samnya, it does not make the dhatu sakarmaka. This is a very tricky situation. The dhatu is akarmaka, but you have a karma pada there. So yatra karma samnya bhavati, tatra dhatuh tu akarmakah asti. Ataha asya vakyasya इत्युक्ते देवदत्तः मासम् आस्ते इति वाक्यस्य निजन्तप्रयोगः यत्र क्रियते तत्र गतिबुद्धिप्रत्यवसानार्थ शब्दकर्म अकर्मकाणाम् अणिकर्तासनौ इत्यनेन आसधातोः अकर्मकत्वं स्वीकृत्य शुद्धकर्तुः निजन्तप्रयोगे कर्मसंज्ञा भवति. We studied this point in details while talking about Nijanta Prakaranam. Shuddha Kartu Gatibuddhi Pratyavasanaartha iti सूत्रेण कर्मणि प्रयोगे कर्मसंज्ञा भवति. अतः मूलवाक्यस्य इत्युक्ते देवदत्तः मासम् आस्ते इत्यस्य निजन्तप्रयोगे आसधातोः अकर्मकत्वं स्वीकृत्य गतिबुद्धि इत्यत्र विद्यमानम् अकर्मकग्रहणं तस्य सामर्थ्यात्, this should be इत्यत्र विद्यमानस्य अकर्मकग्रहणस्य सामर्थ्यात् किं भवति? कश्चन पिता नो चेत् यज्ञदत्तः देवदत्तं मासम् आसयति इति प्रयोगः संगच्छते. So masam, which is the original karma, will remain a karma. Devadatta, which was the shuddha karta, it now becomes another karma. So say pita devadattam masam asayati. अतः अत्र अस्माभिः किं किं दृष्टं? यत्र व्याप्तेः विवक्षा अस्ति तत्र मासम् इत्यस्य कर्मसंज्ञा, अतश्च कारकद्वितीया, अतश्च कर्मणि प्रयोगे देवदत्तेन मासः आस्यते इति प्रयोगः, किंच निजन्तप्रयोगे देवदत्तं मासम् आसयति इति प्रयोगः। परन्तु यत्र अत्यन्तसंयोगं स्वीकृत्य उपपदद्वितीया विभक्तिः भवति तत्र भावे प्रयोगे मासम् इत्यस्मिन् परिवर्तनं न भवति, देवदत्तेन मासम् आस्यते इत्येव प्रयोगः अत्र साधुत्वं प्राप्नोति। एतत् सर्वं, this is one of the beloved topics of Vaiyakarnas, and you will see books discussing this particular example, Masah Asyate versus Masam Asyate, pages after pages. So this is a very, it's at heart of the discussion, one of the discussions in the Karaka Prakaranam. So अत्र माधवीय धातु वृत्तौ अस्मिन् सन्दर्भे किं विवेचनम् अस्ति, कः विषयः, कीदृशी चर्चा कृता अस्ति, तत्सर्वं युष्माकं पुस्तके दत्तमस्ति, पश्यामः. Most of this stuff should now be clear, but I will still walk slow and I will explain. Masam aste, the first part where we are talking about the vyapti. Masam aste इत्यत्र मासम् आसनेन व्याप्नोति इति अर्थः. सकर्मक व्यापन रूप धात्वर्थांगे आसने धातोः वृत्त्या व्यापनापेक्षं मासस्य कर्मत्वम्. कः अर्थः? आस इति धातुः यद्यपि अकर्मकः अस्ति तथापि अयं धातुः पृथग् रूपेण तत्र न प्रयुज्यते. तत्र अर्थे व्याप्तिः इति सकर्मकः धातुः तादृशः अर्थः अपि तत्र सम्मिलितः अस्ति. अतः तस्य साहाय्येन, तस्य अनुषङ्गेन तत्र मास इति शब्दस्य कर्मत्वं भवितुम् अर्हति. एवं च
Now he is talking about the Nijanta form. What happens in the Nijanta form? Evancha masadina sakarmakatve api. Even though masa is going to get a karma samnya, the dhatu is still going to be akarmaka. So it's going to behave by gati buddhi pratyavasanartha sutram. Ataha atra masadina sakarmakatve api तत्र तत्र अकर्मकग्रहणेषु कालभावादुगन्तव्यदेशव्यतिरिक्तेन कर्मणा अकर्मकाणां ग्रहणम् इति आसयति मासं देवदत्तम् इति प्रयोज्यस्य कर्मत्वं भवति. The dhatu is still akarmaka except for these things, kala, bhava, adva, and so on. It is still akarmaka. Therefore, you will be able to use the akarmaka property, and while converting it to nijanta form, the shuddha karta will get the dvitiya or will get the karmatva. Asayati masam devadattam iti prayogyasya gatibuddhi iti karmatvam bhavati. तथा च अणावकर्मकात् चित्तवत्कर्तृकात् इति नित्यं परस्मैपदम्. We'll ignore that, it's not needed. एवं लह कर्मणि च, this part is important. एवं लह कर्मणि च इत्यादीना विधीयमाना लादयः अपि अस्य वस्तुतः मासादीना सकर्मकत्वाद् अकर्मकग्रहणेन अकर्मकत्वाच्च भावकर्मणोः उभयोः अपि भवन्ति. Very important and loaded statement. Understand this point carefully. There is a sutram in Ashtadhyayi, lak karmani cha bhave cha karmakebhyah. This sutram, lak karmani cha bhave cha karmakebhyah, it tells us how the lakaras are to be applied. Lakaraha sakarmakebhyah dhatubhyah कर्तरि भवन्ति कर्मणि भवन्ति. लकाराः अकर्मक धातुभ्यः कर्तरि भवन्ति भावे भवन्ति इति अस्य सूत्रस्य आशयः. What does this mean? If you have a sakarmaka dhatu, then you can either use the kartari form on the dhatu or you can use the karmani form on the dhatu. You cannot use the bhavi form. This is obvious and all of us know this, but there is a specific system, there is a sutram, shastra that lies around all this, and it is given by the sutram lak karmani cha bhave cha karmakebhyah. If the verb is sakarmaka, you have only either kartari or karmani, you don't have a choice of bhave. If the verb is akarmaka, you have only have a choice of kartari and bhave and not karmani. Idanim kimasti pashyamah. अत्र देवदत्तः मासम् आस्ते इत्यत्र आस इति धातुः मूलरूपेण अकर्मकः, परन्तु मासम् इति कर्मपदमस्ति, अतः अस्मिन् सन्दर्भे अस्य सकर्मकत्वम्. अनेन प्रकारेण आस इति धातोः एकस्मिन्नेव स्थले सकर्मकत्वम् अपि अकर्मकत्वम् अपि, अतः लक्कर्मणि च भावे च कर्मकेभ्यः इति सूत्रेण अस्य धातोः कर्तरि प्रयोगः, कर्मणि प्रयोगः, भावे प्रयोगः सर्वमपि अत्र संगच्छते. That's exactly what is written over here. लक्कर्मणि च इत्यादीना विधीयमानाः लादयः अपि वस्तुतः मासादीना सकर्मकत्वात्. If it is sakarmaka, it will be karmani. Kartari is common, we can ignore that. But if it is sakarmaka, it will be kartari. So masadina sakarmakatvat akarmakagrahanena akarmakatvat. So it will be bhavi. So masadina sakarmakatvat akarmakagrahanena akarmakatvat bhavakarmanoho ubhayoho api bhavanti. And then he gives the example आस्यते मासं देवदत्तेन. देवदत्तेन आस्यते इति भावे प्रयोगः. किमर्थं भावे प्रयोगः? अत्र कर्मपदं नास्ति, मासम् इत्यत्र उपपदद्वितीया विभक्ति, अतः तस्याः परिवर्तनं न भवति. द्वितीया विभक्ति एव तत्र मासम् इति विधीयते. अतः आस्यते मासं देवदत्तेन इत्यत्र द्वितीया विभक्तिः अयं भावे प्रयोगः. आस्यते मासः देवदत्तेन इत्यत्र प्रथमा विभक्तिः अयं कर्मणि प्रयोगः. अनेन प्रकारेण भावकर्मणोः उभयोः अपि अत्र प्रयोगः
आस्यते मासं देवदत्तेन, आस्यते मासः देवदत्तेन। अनेनैव प्रकारेण तव्य, तव्यत्, खल् इत्यादीनां विषये अपि भवति। आसितव्यं मासम्, आसितव्यः मासः। So masam versus masah. Swasam masam. So su is there. So this is the khal pratyaya. You do not need to worry about that right now. So swasam masam, swaso masah, and so on. Tavya khaloho nalokaveti karmani shashtha nishedhaha. That's again a different discussion. You do not need to worry about it right now. Eventually he says, ayam cha prakaraha. All this discussion, you will not find it one or two places, but it is at the heart of the Karaka Prakaranam. All grammarians love to talk about this topic, and you will see this particular example, Masaha Asyate and Masam Asyate, everywhere ranging from Prauda Manorama and Shekhara and so on. So, Ayam cha Prakaraha, अकथितञ्च कालाध्वनोः इत्यादौ भाष्य कैयट पदमञ्जर्यादिषु सहस्रशः स्फोरितः has been discussed again and again and again and again. अस्माभिः अपि भवतौ प्रपञ्चतः. We also have spent some lines, some paragraphs on explaining this particular topic. So the central theme, most important aspect of this particular discussion is लक् कर्मणि च इत्यादीना विधीयमानाः लादयः मासादीना सकर्मकत्वात् अकर्मकग्रहणेन अकर्मकत्वात् भावकर्मणोः उभयोः अपि भवन्ति। अतएव आस्यते मासं देवदत्तेन, आस्यते मासः देवदत्तेन इति उभयथा प्रयोगः अत्र संगच्छते। Now, here is something that is not there in the book, but I just want to mention it for people who would like to do a little bit of advanced study. So, idanim asmabhi kim drushtam? देवदत्तः मासम् आस्ते इत्यत्र मासम् इति कर्मपदं स्वीक्रियते चेत् देवदत्तेन मासः आस्यते इति प्रयोगः। परन्तु मासम् इति उपपदद्वितीया स्वीक्रियते चेत् देवदत्तेन मासम् आस्यते इति प्रयोगः। वस्तुतः तु देवदत्तः मासम् आस्ते इत्यत्र मासम् इति कर्मपदस्य उपस्थितौ अपि आस्ते इत्यस्य वैयाकरणैः अकर्मकत्वमेव स्वीक्रियते. So what the grammarians say is that the kala, adhva, desha and so on, even in presence of all these karma padas, the dhatu is still akarmaka, which means that an akarmaka dhatu by lakkarmani cha bhave cha karmakebhyah will only go in the bhave form, will not go in the karmani form, and therefore masam iti karmapadasya upasthitau api आस्ते इत्यस्य अकर्मकत्वमेव स्वीकृत्य तस्य आस्यते इति भावे निर्देशः क्रियते. Now, once there is a bhave nirdesha, masa is anabhihita, so it can still go in the dvitiya by karmani dvitiya. So as long as it was a karmani prayoga, masa was abhihita, so there was no choice but to apply a prathama by pratipadikartha linga parimana vachana matre prathama. But now, because asyate is a bhave prayoga, the karma can stay in dvitiya. Ataha कर्मणः अनभिधानात् तस्य कर्मणि द्वितीया इति द्वितीया एव भवति. अतः मासम् इति कर्मपदस्य उपस्थितौ अपि देवदत्तेन मासम् आस्यते इति प्रयोगः सिद्ध्यति. So technically devadattena masam asyate, this prayoga is actually a bhave prayoga with the karma padam masam remaining in dvitiya. But all this topic is extremely advanced. It is not elaborated in your book, in your lekha, so we will not be discussing about it in further details. There is one last point remaining and we should be done with this lesson. Tatra agre अस्य वार्तिकस्य विषये कश्चन सूक्ष्मः विषयः अस्माभिः ज्ञेयः. सरलः एव अस्ति. All the complexity is hopefully eventually over. So तत्र कालाभावाध्वगन्तव्याः कर्मसंज्ञा ह्यकर्मणाम् इति वार्तिकेन यत्र कर्मसंज्ञा विधीयते तत्र अकर्मकधातूनां विषये एव इयं कर्मसंज्ञा भवति. The sutra or the vartika itself says akarmanam karma samya. अस्य वार्तिकस्य प्रयोगः केवलम् अकर्मकधातूनां विषये एव कर्तव्यः. सकर्मकधातूनां सन्दर्भे अस्य वार्तिकस्य प्रयोगः न क्रियते. अतः
देवदत्तः मासं वेदं पठति। अस्मिन् वाक्ये मासशब्दस्य कर्मसंज्ञा नास्ति। देवदत्तः मासम् आस्ते इत्यत्र मासशब्दस्य कर्मसंज्ञा भवितुम् अर्हति। आस इति अकर्मकधातुः अस्ति, परन्तु देवदत्तः मासं वेदं पठति इत्यत्र पठधातोः सकर्मकत्वात् मास इति शब्दस्य कर्मसंज्ञा न भवति। अत्र उपपदद्वितीया विभक्तिः एव प्रयुज्यते। अत्यन्तसंयोगं स्वीकृत्य अत्र कालाद्धनोरत्यन्तसंयोगे इति उपपदद्वितीया विभक्तिः। अतः अस्य कर्मणि प्रयोगे अपि मासम् इत्येव तत्र शब्दः तिष्ठति, तस्य प्रथमायां परिवर्तनं न भवति। देवदत्तेन मासं वेदः पठ्यते, एतादृशः एव प्रयोगः सङ्गच्छते। यदि देवदत्तः मासं वेदं पठति इत्यत्र मासशब्दस्य यदि कर्मसंज्ञा स्यात्, जस्ट लाइक देवदत्तः मासम् आस्ते तत्र मासशब्दस्य कर्मसंज्ञा आसीत्, तेनैव प्रकारेण अत्रापि यदि मासशब्दस्य कर्मसंज्ञा स्वीक्रियेत तर्हि तत्र कर्मणि प्रयोगे गौणे कर्मणि द्वैहादे इति कारिकया अस्य प्रथमायाम् एव प्रयोगः भवितुम् अर्हेत्, येन देवदत्तेन मासः वेदं पठ्यते इति मासशब्दस्य प्रथमा घटितं वाक्यं सिद्ध्येत्। तादृशाः प्रयोगाः न श्रूयन्ते। एतद् अनुचितमस्ति। एतस्मिन् विषये व्याकरणेषु ग्रन्थेषु किमपि स्पष्टरूपेण लिखितं नास्ति, परन्तु तादृशाः प्रयोगाः शिष्टैः न कृताः, तादृशाः प्रयोगाः न विद्यन्ते। अतः अत्र केवलं देवदत्तेन मासं वेदः पठ्यते, एतादृशाः एव प्रयोगाः साधुरूपेण स्वीकृताः सन्ति। वार्तिके अपि कर्मसंज्ञा ह्यकर्मणाम् इति केवलम् अकर्मकधातूनां विषये एव अस्य वार्तिकस्य प्रयोगः करणीयः इति अपि स्पष्टरूपेण उक्तम् अस्ति। अनेन प्रकारेण एतयोः द्वयोः पाठयोः मिलित्वा देवदत्तः मासम् आस्ते इत्यस्य वाक्यस्य द्विधा अर्थसङ्गतिः। एकस्मिन् प्रकारे एकस्यां पद्धतौ देवदत्तेन मासः आस्यते इति कर्मणि प्रयोगः, अन्यया पद्धत्या च देवदत्तेन मासम् आस्यते इत्यपि प्रयोगः साधुत्वं प्राप्नोति इति सर्वम् अत्र चर्चितं वर्तते। अत्रैव भवतां पुस्तके विद्यमानस्य 88-शततमस्य 89-शततमस्य च पाठस्य अध्ययनं समाप्तम्। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 48-शताधिकशततमः पाठः द्विकर्मकधातूनां विषये एकं लघुविषयं प्रतिपादयति। This part should be extremely easy. Dvikarmaka dhatus have been dealt in details in Bhashapaka 1, so you all must be already aware of these. येषां धातूनां द्वे कर्मपदे भवितुम् अर्हतः तेषां द्विकर्मकधातवः इति संज्ञा भवति। माता पुत्रं गृहं नयति, पितामहः पौत्रं कथां कथयति, निर्धनः धनिकं धनं याचते इति भिन्नानि उदाहरणानि। अत्र प्रत्येकस्मिन् वाक्ये कर्मद्वयम् अस्ति। एतेषां सर्वेषां वाक्यानां भिन्नरूपेण लेखनम् अपि सम्भवति। माता पुत्रं गृहे नयति, पितामहः पौत्राय कथां कथयति, निर्धनः धनिकात् धनं याचते, एतादृशम् अपि एतेषां लेखनं सम्भवति। अतः पूर्वं विद्यमाने वाक्ये कर्मद्वयं, तदनन्तरं विद्यमाने वाक्ये एकमेव कर्म। यत् कर्मपदं नो चेत् यः शब्दः कर्मपदरूपेणैव तिष्ठति तस्य प्रधानं कर्म इति संज्ञा दीयते। यस्य किञ्चित् अन्येनापि कारकेण निर्देशः भवितुमर्हति तस्य गौणं कर्म इति संज्ञा दीयते। फलाश्रयभूतं यत् कर्म तत् प्रधानं कर्म, कर्तृरीप्सिततमं कर्म इति सूत्रेण तत्र कर्मसंज्ञा।
अपादानादिकारकैः अविवक्षितं यत् कर्म तद् गौणकर्म. So understand this. यदि अपादानादिकारकेण तस्य विवक्षा भवति, if you have the intention of using apadana or other karakas, then you will not use the karma on it. But when you do not have the intention of using apadana and others, you will use the karma karaka on it. So for pradhana karma, you do not have a choice. It has to be karma karaka. For the other one, the gauna karma, you have a choice. So yatra apadanadi karakaihi tasya nirdeshah bhavati, तत्र गौणकर्म इति संज्ञा न विद्यते, तत्र कर्मपदम् अपि नास्ति. परन्तु अपादानादिकारकैः अविवक्षितं, तर्हि तत्र गौणकर्म इति संज्ञा भवति. अतः अपादानादिना अन्येन केनचित् कारकेण निर्देशः सम्भवति, परन्तु तादृशी विवक्षा नास्ति, अतः कर्मत्वेन तत्र निर्देशः कृतः, तत् गौणकर्म. तस्य अकथितञ्च इति सूत्रेण कर्मसंज्ञा भवति. अपादानादिविशेषैः अविवक्षितं कारकं कर्मसंज्ञं स्यात् इति अत्र कौमुद्याम् उच्यते. So understand this point. There are two sutras that give karma samya. अष्टाध्याय्यां कारक प्रकरणं भिन्नम् अस्ति, विभक्ति प्रकरणं भिन्नम् अस्ति. कारक प्रकरणम् is present in 1.4 प्रथमाध्यायस्य चतुर्थे पादे. विभक्ति प्रकरणम् is present in 2.3 द्वितीयाध्यायस्य तृतीये पादे. So in 1.4 he basically says this is karta, this is karma, this is karana, this is sampradana, and so on. Then we jump to 2.3 and then he will say whatever you learned as karana will become tritiya, whatever you learned as sampradana will be chaturthi, and so on. So two completely separated concepts. अतः कर्म संयम कथं भवति इति चेत् प्रधानं यत् कर्म तस्य कर्तृरीप्सिततमं कर्म इति कर्म संज्ञा, गौणं यत् कर्म तस्य अकथितं च इति कर्म संज्ञा. In your book they say कर्मणि द्वितीया इत्यनेन कर्म संज्ञा. I assume that's going to be a typo. तत्र द्वितीया विभक्तिः केन सूत्रेण भवति, कर्मणि द्वितीया इति सूत्रेण द्वितीया विभक्ति, कर्म संज्ञा केन सूत्रेण भवति, तत्र सूत्रद्वयं, कर्तृरीप्सिततमं कर्म इति कर्म संज्ञा, नो चेत् अकथितं च इति गौणकर्मणः कर्म संज्ञा. तत्र कति द्विकर्मकाः धातवः, 16 धातवः. एतेषां सर्वेषां धातूनां तथा च एतेषाम् अर्थे प्रयुज्यमानानाम् अन्येषाम् अपि धातूनां द्वे कर्मपदे भवतः. So it is not necessary that the dhatu is present in this list. It can be present in this list or a synonym of that dhatu can be present in this list. So for example, bru is there. So vada and vacha and katha, bhasha are all included. Musha is there. So chura is included. Anena prakareण तादृशः अर्थः अत्र विद्यते चेदपि पर्याप्तम्. अतः एतेषां सर्वेषां धातूनाम् एतेषाम् अर्थे प्रयुज्यमानानाम् अन्येषां धातूनां द्वे कर्मपदे भवतः. अत्र प्रधानकर्मणः नित्यं कर्म संज्ञा, गौणकर्मणः अन्यत् कारकत्वम्. Just like the way we saw earlier, धनिकात् धनं याचते and so on. So तत्र अन्यत् कारकम् इत्युक्ते कीदृशं कारकम्, अस्मिन् सन्दर्भे पंडितानां मतभेदाः वर्तन्ते. Nagesha has a different opinion, Bhattoji Dikshita has a different opinion. इदानीन्तनकाले सिद्धान्तकौमुद्यां पाठिताः पद्धतिः एव तत्र प्रामुख्येन स्वीकृता अस्ति. So many years ago I wrote this article on Dvikarmaka Dhatus. The link I have added it in the presentation. Please go through it. All the 16 dhatus with their example, what is the pradhana karma, what is the gauna karma, and how the sentence can be written without using the dvikarmaka part. So all that has been explained for all the 16 dhatus in this particular article. So tatra idanintanakale siddhantakaumudyam पाठिता पद्धतिः एव अत्र प्रामुख्येन प्रयुक्ता स्वीकृता अस्ति. एतत् सर्वं, none of this is really there in your book. भवतां पुस्तके किम् अस्ति चेत् एकवाक्येन सारांशः तस्य लेखस्य वक्तुं शक्यते.
ब्रू धातोः समानार्थकः कथ इति धातुः अपि द्विकर्मकः अस्ति, अतः तत्र गौणकर्मणः संप्रदानत्वेन अपि प्रयोगः संभवति. If you see in this list, there will be the bru dhatu over here. The gauna karma can also be represented using sampradana. So tatra pitamaha pautram katham kathayati. You use both the karma padas, or pitamaha pautraya katham kathayati iti ubhayatha prayogaha sadhutvam prapnoti. That's all that is there in your book. So the remaining stuff that I talked right now is just a preparation. This is the theme of this lesson. Katha iti dhatuhu dvikarmakah asti, atah tatra पितामहः पौत्रं कथां कथयति, पितामहः पौत्राय कथां कथयति इति उभयथा साधुत्वं प्राप्नोति. तत्र कश्चन अन्यः अपि लघुविषयः वर्तते. द्विकर्मकत्वं भिन्नप्रकाराणां वर्तते. इदानीम् अस्माभिः इदम् एकस्य प्रकारस्य द्विकर्मकत्वं दृष्टं. पूर्वं निजन्तप्रकरणस्य अध्ययनसमये अस्माभिः अन्यप्रकारकत्वं द्विकर्मकत्वम् अपि दृष्टं. तत्र गतिबुद्धिप्रत्यवसानार्थ इति सूत्रेण शुद्धधातोः कर्तृपदस्य, so I missed that word over here, गतिबुद्धि इति सूत्रेण शुद्धधातोः कर्तृपदस्य इत्युक्ते शुद्धकर्तुः कर्मसंज्ञा भवति, तत्रापि द्विकर्मकत्वं भवति. So dvikarmaka concept is not just limited to this duyach pachdanda. That is one type of dvikarmakatva. It is given by akathitam cha sutram. There are other types of dvikarmakatva. 3, 4, 5 types of dvikarmakatvas are there. We'll just take one of them for example for now. Gati buddhi ityenena sutrena dijanta prayoge shuddha kartuhu kutrachit karmatvam bhavati. So that is other type of dvikarmakatva. Yatha pita putram gramam gramayati. So grama is the original karma, but putra, which was the shuddha karta, has also become the karma. We call it prayojya karma. Pita putram gramam gramayati, mata shishum annam bhojayati. Aparam udharanam. Swami sevakam bharam gramam harayati. So ru dhatu is basically dvikarmaka. द्वियाच पचदंड प्रचिचिप प्रशासजी मतमुषा कर्मयुग स्याद कथितम तथास्य नीरु कृष्वहम. So ru is basically dvikarmaka. When you convert that into the nijanta prayoga, the shuddha karta also becomes karma. So rukroranyatarasyam iti sutram. So swami sevakam bharam gramam harayati iti api prayoga sadhutvam prapnoti. So this is an example of trikarmaka. 4 karmas, 5 karmas are also seen in rare cases. But the bottom line over here is that all these dvikarmaka dhatus are different than the original set of dvikarmaka dhatus given by Duyyacha Pachkarika. So tatra Duyyacha Pach iti karikaya yesham dvikarmakatvam asti. तेषां विषये एव गौणकर्मणः अपरेण कारकेण निर्देशः संभवति. So we said that earlier pitamaha pautram katham kathayati, pitamaha pautraya katham kathayati. Both the sentences are correct. We were able to use the sampradana on the gauna karma. That luxury is reserved, that feature is reserved for those 16 dhatus. Other type of dvikarmaka dhatus that you see, like the one that is there in the nijanta prayoga and so on, there are a few others. एतेषां विषये संप्रदानादिकारकेण निर्देशः न भवति. अतः पिता पुत्रं ग्रामं गमयति इत्यस्य स्थाने पिता पुत्राय ग्रामं गमयति, नो चेत् माता शिशवे अन्नं भोजयति. एतादृशाः प्रयोगाः नैव भवितुम् अर्हन्ति इति अत्र आशयः. अत्रैव भवतां पुस्तके विद्यमानस्य 84-अधिकशततमस्य पाठस्य अध्ययनं समाप्तम्. भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 85-अधिकशततमः पाठः. अस्मिन् पाठे दृश् धातोः
णिजन्त प्रयोगे कीदृशी कर्मसंज्ञा भवति तस्मिन् विषये केचन नियमाः उक्ताः सन्ति। दृशधातोः विषये पूर्वमपि अस्माभिः दृष्टं। दृश इति धातोः णिच् प्रत्यये कृते णिचश्च इति तत्र उभयपदित्वं भवति। दर्शयति दर्शयते इति उभयथा प्रयोगः। तत्र दर्शयति इति धातोः विषये पूर्वम् अस्माभिः णिजन्तप्रकरणस्य अध्ययनसमये दृष्टमासीत्। दर्शयति इति प्रयोगः यत्र भवति तत्र दृशेश्च इति वार्तिकमासीत्। रिमेम्बर्, डोंट फॉरगेट व्हाट वी लर्न्ड अर्लियर। गतिबुद्धिप्रत्यवसानार्थ इत्यस्मिन् सूत्रे भिन्नानि वार्तिकानि आसन्। तत्र एकं वार्तिकं दृशेश्च इति। तेन वार्तिकेन दृशधातोः विषये शुद्धकर्तुः ण्यन्ते णिजन्तप्रयोगे कर्मसंज्ञा भवति। अतः पुत्रः शुकं पश्यति इत्यस्य परिवर्तनं कृत्वा पिता पुत्रं शुकं दर्शयति इति शुद्धकर्तुः कर्मत्वेन प्रयोगः क्रियते। एतत् सर्वं कस्य विषये? दर्शयति इति शब्दस्य विषये। दृशधातोः णिच् प्रत्यये कृते वस्तुतः उभयपदित्वं भवति। तत्र दर्शयति दर्शयते इति उभयथा प्रयोगः सिद्ध्यति। तत्र दर्शयति इति परस्मैपदे प्रयोगः यत्र भवति तत्र शुद्धकर्तुः दृशेश्च इति वार्तिकेन ण्यन्ते कर्मसंज्ञा भवति। दर्शयते इति आत्मने प्रयोगः यत्र भवति तत्र इदानीं किञ्चित् नूतनरूपेण पश्यामः। दर्शयते इति आत्मने पदे प्रयोगः यत्र भवति तत्र अभिवादी दृशोः आत्मने पदे वा इति वाच्यम् इति वार्तिकेन शुद्धकर्तुः णिजन्तप्रयोगे विकल्पेन कर्मसंज्ञा भवति। So for darshayati it was compulsory. For darshayate we say atmanepade va iti vachyam. So vikalpena karma samnya bhavati. Karma samnya asti ched dvitiya vibhaktihi pita putram shukam darshayate. Karma samnya nasti ched pita putrena shukam darshayate. So just like the way pita putrena grantham lekhayati, lekham lekhayati, katham lekhayati, तथैव पिता पुत्रेण शुकं दर्शयते इति अत्र उभयथा साधुत्वं प्राप्नोति। अतः किं दृष्टं? दर्शयति इति यत्र प्रयोगः तत्र पुत्रम् इति कर्मपदं, दर्शयते इति यत्र प्रयोगः तत्र विकल्पेन कर्मपदम्। अतः पुत्रं शुकं दर्शयते, पुत्रेण शुकं दर्शयते, उभयथा साधु। इदानीं let's focus on this particular statement. पिता पुत्रं शुकं दर्शयति। पूर्वस्मिन् पाठे पूर्वस्मिन् लेखे अस्माभिः द्विकर्मकधातूनां विषये चिन्तनं कृतं। तत्र तस्य चिन्तनस्य अन्ते कः निर्णयः अस्माभिः दृष्टः इति चेत् यत्र दुह्याच पच इत्यस्याम् आवल्यां विद्यमानः द्विकर्मकः धातुः अस्ति तत्रैव अन्यकारकस्य विवक्षा अस्ति। यदि णिजन्तप्रयोगेण तत्र द्विकर्मकत्वं सिद्ध्यति तर्हि तत्र अन्यकारकस्य प्रयोगं न कर्तुं शक्यते। We saw a few examples also there. पिता पुत्राय ग्रामं गमयति, माता शिशवे ओदनं भोजयति. You cannot say like that. You have to use a द्वितीया विभक्ति. अतः पिता पुत्रं शुकं दर्शयति इत्यत्रापि पुत्रम इति अवश्यं द्वितीया भवेत्. This dhatu is not in the list of 16 dhatus, so you do not have a luxury of having a separate karaka instead of the karma karaka over here. Having said that, यद्यपि दृशेश्च इति वार्तिकेन दर्शयति इत्यस्य योगे शुद्धकर्तु कर्मसंज्ञा भवति, अतः पिता शिशुं शुकं दर्शयति इति प्रयोगः। तथापि specifically for this दृश धातु बहुत्र संप्रदानकारकस्य विवक्षां कृत्वा चतुर्थी विभक्तिः अपि प्रयुक्ता दृश्यते। यथा तत्तद्भूमिपतिः पत्न्यै दर्शयन् प्रियदर्शनः इति रघुवंशे प्रयोगः। धनुर्दर्शय रामाय इति रामायणे प्रयोगः। भगवद्गीतायां दर्शयामास पार्थाय
पार्थाय इति संप्रदानेन प्रयोगः। अनेन प्रकारेण विशिष्टरूपेण दृश्य इति धातोः विषये संप्रदानकारकस्य विवक्षां कृत्वा यद्यपि तत्र मूलरूपेण कर्मकारकं भवेत् तथापि संप्रदानकारकस्य विवक्षा, द intention of speaking is the sampradana. Sampradana has a lot of interesting aspects. We will not go in the details, but generally in the loka you see that the intention for these particular situations is sampradana. अतः अत्र चतुर्थी विभक्ति प्रयुक्ता अस्ति। एतादृशेषु स्थलेषु कथं साधुत्वम् उच्यते इति चेत् there is a very phenomenal siddhanta at the center of the heart of the कारक प्रकरणम। कारकाणि विवक्षया भवन्ति। The karaka that you use in your sentence depends on the intention that you are trying to convey. So when you want to treat something as an instrument, a karana, you use tritiya. When you want to treat something as, say, adhikarana, if that is your intention, you use saptami. If you have an intention of treating it as a sampradana, you use chaturthi. So anena prakarena karakani vivakshaya bhavanti iti siddhantam svikritya karma karakasya avivaksham अन्य कारकस्य विवक्षां मत्वा तादृशस्य कारकस्य प्रयोगः भवति। एतेषु उदाहरणेषु, अत्र यानि उदाहरणानि दर्शितानि, एतेषु उदाहरणेषु अनेनैव सिद्धान्तेन कर्मकारकस्य अविवक्षा संप्रदानकारकस्य विवक्षा, अतः अत्र संप्रदानकारकस्य प्रयोगः कृतः इत्येव वैयाकरणैः समाधानं दीयते। अस्मादेव कारणात् तस्मै दर्शयति इति प्रयोगाः, लौकिकप्रयोगाः अपि साधुत्वं प्राप्नुवन्ति, अस्माभिः कर्तुं शक्यन्ते इति आशयः। Now, so far so good, but this is basically like putting an axe on the root. Karakani vivakshaya bhavanti means what? Any random person can use any karaka and say this is my vivaksha and the whole system will collapse. So karakani vivakshaya bhavanti is a two-edged, double-edged sword. We have to use it properly. So karakani vivakshaya bhavanti asya kaha arthaha iti chet अन्य कारकस्य प्रयोगेण अपि लोके अर्थज्ञानं सरलरूपेण भवति चेत् तस्य अन्यकारकस्य विवक्षा भवितुमर्हति। You cannot randomly use adhikarana everywhere in your sentence and say that is my vivaksha. Nobody will understand what you are trying to say. So each karaka has a certain meaning associated with it, or technically to be correct, each karaka has multiple sets of meanings associated with it. In some cases there might be a vivid overlap. When such an overlap is observed, you have a choice and you employ the siddhanta karakani vivakshaya bhavanti. But if there is no overlap whatsoever, then it does not make sense, or you are not technically allowed to randomly pick a karaka and use according to your whims and fancies. So अन्य कारकस्य प्रयोगेण यत्र लोके अर्थज्ञानं सरलरूपेण भवति तत्रैव अन्य कारकस्य विवक्षा भवति. How do you do that vivaksha, or how do you use that sentence? Why do we say tasmai darshayati is also correct? लोके प्रचलितां भाषां शिष्टप्रयोगाञ्च दृष्ट्वा एताः निर्णयाः क्रियन्ते. अतः अत्र शिष्टाः भाषायाः प्रयोगं कथं कुर्वन्ति इति दृष्ट्वा तत्र कथम् उचिता विवक्षा वर्तते इत्यस्य निर्णयः करणीयः। अस्याः एव कारकाणि विवक्षया भवन्ति इत्यस्याः कानिचन उदाहरणानि साहित्यात् स्वीकृतानि सन्ति। रामलक्ष्मणयोश्चापि दर्शयिष्यामि सुव्रत। अत्र दर्शयिष्यामि दृश इति धातोः निजन्तप्रयोगः, तत्र रामलक्ष्मणयोः इति षष्ठीशेषे इति षष्ठी विभक्ति कृता अस्ति। वस्तुतः अत्र द्वितीया विभक्ति कर्मत्वं भवेत्, परन्तु कर्मणः अविवक्षा, कस्यापि कारकस्य विवक्षा नास्ति, अतः षष्ठीशेषे इति षष्ठी विभक्ति अत्र प्रयुज्यते। Very well known example, next one, bharya bibhyati tasmin kaye. Bhi dhatu has panchami, bhitrarthanam bhaya hetu, even kids know it. Parantu atra apadanasya avivakshayaam adhikaranasya vivakshayaam saptamyadhikarane च इत्यनेन सप्तमी विभक्ति प्रयुज्यते। कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे.
अपादानस्य अविवक्षा अस्ति. So बिभ्यति would require अपादान, तस्य अविवक्षा. Fair enough. संयुगे might require अधिकरण. कस्मिन् संयुगे, तस्यापि अविवक्षा. So अपादानस्य अविवक्षा, अधिकरणस्य च अविवक्षा, कस्यापि कारकस्य विवक्षा नास्ति. अतः अत्र षष्ठीशेषे इति षष्ठी विभक्तिः प्रयुज्यते. अस्मिन् सन्दर्भे प्रौढमनोरमायाम् अयमेव विषयः स्पष्टीकृतः अस्ति. न चैवं संयोगस्य एव अपादानसंज्ञापत्तिः परया अधिकरणसंज्ञया बाधात्. So one might use apadana that gets blocked by the adhikarana. Adhikaranatva avivakshayam. When that is also not the intention, you can use shashti sheshe and say kasya bibhyati. So all these are basically the existing prayogas that are being justified by saying karakani vivakshaya bhavanti. So we have a fundamental siddhanta called karakani vivakshaya bhavanti, and it has been employed because there doesn't seem to be a better way to justify these prayogas. So it has been employed, and employing these karakani vivakshaya bhavanti, this siddhanta does not really destroy the meaning completely. So atra, by looking at a little bit of overlap in the individual meanings of the karakas, the grammarians have confirmed that you can use this particular siddhanta over here. That does not mean we can randomly start our vivaksha, our whims and fancies, and use whatever karakas you want wherever. अन्यकारकस्य प्रयोगेण लोके अर्थज्ञानं सरलरूपेण भवति चेदेव तत्रापि लोके प्रचलितां भाषां शिष्टप्रयोगान्, not just one off prayoga in the literature, but the prayogas that are currently seen by the shishtas, used by the shishtas, तां दृष्ट्वा एव कारकाणि विवक्षया भवन्ति इत्यस्य प्रयोगम् अत्र कर्तुं शक्नुमः. अत्रैव भवतां पुस्तके विद्यमानस्य 85-अधिकशततमस्य पाठस्य अध्ययनं समाप्तम्.